तेषां मङ्गलं येषां हृदि स्तो भगवान् देवलगनां सुदिनां तदेव ताराबलं चन्द्र विद्याबलं देवबलं तदेव लक्ष्मीपते ते लाभतेषां जयत्तेषां कुतस्तेषां पराजया येषामिन्देवरस्यामो यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्बोधिर् अनन्या चिन्तयन्तो मा ये जनाः परिपासते तेषां नित्ययुक्तानां स्मर्ते सकलकल्याणं भाजनं यत् जायते पुरुषं तमजं नित्यं सर्वे द्वारम्भकारेषु त्रयस्तु भुवनेश्वरः देवाः सन्तु नासिद्धिः विद्वेदं माधवं नृण्ये दण्डपाणि च भैरवं वन्दे काशीगुहां गङ्गा वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा विनायकं गुरुवानो ब्रह्मा विष्णु महेश्वरान् सरस्वतीं प्रणम्यादो श्रीमन्महागणाधिपतये नमः।